श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। ओम श्रियःकान्तो वरन्तो वरगुणगणैकास्पदवपुः शेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनसुषामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यांस्तदादिष्टेन वर्त्मना ब्रह्मसूत्र पदान्तस्थवेदान्तार्थप्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये प्रथमः वैराग्यपादः। तत्र क्रमप्राप्तं षष्ठमधिकरणम् अन्याधिष्ठिताधिकरणम्। अन्तिमाधिकरणं च अस्मिन् पादे। अस्य पादस्य अन्तिमम् अधिकरणम् इत्यपि वक्तुं शक्यते, चरमम् अधिकरणम्। तत्र जीवाः अवरोहन्ति आकाशादिभावं प्राप्नुवन्ति, तत्रापि सादृश्यभावः एव इत्युक्तम्। एवञ्च व्रीहिभावपर्यन्तमपि सादृश्यभावः, व्रीहि अनन्तरं पुनः कथं? तर्हि व्रीहि शरीरं प्राप्नोति वा? व्रीहिशरीरकः इति चेत् तदानीं तत् शरीरप्राप्त्या पुनः तत्रापि सुखदुःखादि अनुभवः भवेत् खलु। अतः तत्र उपपादयति, तत्र तु संश्लेषमात्रम्। वायुभावः, मेघभावः, वर्षभावः इत्यत्र तु तत्सादृश्यभावः प्रोक्तः। प्रवर्षति ओषधिरूपेण भवति, तत्रापि सादृश्यभावः। यतोहि तत्र कुत्रापि कर्मानुभूतिः नास्ति, कर्मानुभवाभावात्, कर्मफलानुभवाभावात् इति उक्तम्। अतः वेगेन आगच्छति, नातिचिरेण। तर्हि धान्यादिभावं व्रीह्यादिभावं प्राप्नोति, व्रीहिः पुनः अन्नरूपेण भवति, अन्नरूपेण भूत्वा पक्वतां भूत्वा भगवत्सन्निधिं येत्य प्रसादरूपतां प्राप्य पुरुषस्य वैश्वानराग्नौ प्रवेशं करोति। तत्र व्रीह्यादिभावः अपि अस्ति खलु, तत्र किं तर्हि कर्मफलभोगः अस्ति वा? तर्हि व्रीहिभावः शरीरभावः कथं? न, तत्र तु व्रीह्यादिभावे व्रीहिः भावः वैश्वानराग्नौ प्रवेशः, तत्र वीर्यादिभावः, अनन्तरं योषिति प्रवेशः, तत्र शुक्रशोणितादिरूपेण भावः। तत्र तु कर्मफलभोगः नास्ति खलु, चेत् तत्र सर्वत्रापि संश्लेषमात्रम्। यावत्पर्यन्तं एषः कर्मानुभवयोग्यं पाञ्चभौतिकं देहं न अधिगच्छति, तावत्पर्यन्तं तु कर्मानुभूतिः न भवति, अनुभवः न भवितुमर्हति। अतः तत्र सर्वत्रापि संश्लेषमात्रम्।
इति सादृश्यसंश्लेषयोः को भेदः? सादृश्यम् इति चेत् तत् सदृशः भवति इत्यर्थः। नाम वायुसदृशः, मेघसदृशः, वर्षसदृशः भवति। शरीरं नाधिगच्छति, तत् सदृशं किमपि अधिगच्छति। यतोहि आगन्तव्यं खलु। गमनादिकमपि वर्तते, परन्तु कर्मानुभवः नास्ति। अतः सादृश्यम् इत्युक्तम्। शरीरप्राप्तिं विना कर्म अनुभवः न भवितुमर्हति। अत एव भवद्भिः श्रुतं स्यात्, आत्महत्यादिकं भवति चेत् एतस्य कृते शरीरोपलब्धिः न भवति, तत् सदृशेनैव भवति, केवलं वायुवादिसदृशरूपेणैव भवति। शरीरप्राप्तिः यदा भवति तदानीमेव कर्मानुभवः। अत एव अन्यान्यशरीरादिकं प्रविश्य तत्र कर्मानुभवं करोति। प्रेतशरीरादिकम् एवं भिन्नभिन्नरूपेण भवति खलु कर्मानुभवः अवशिष्टः चेत् तदानीम् अत्रैव अन्यस्य कस्यापि शरीरं प्रविश्य आश्रयरूपेण उपादाय तत् करोति। अत एव वदन्ति बह्वन्नभोजनादिकं किमपि अवशिष्टं चेत् सः एतस्मिन् शरीरे प्रविश्य उपविश्य सादृश्यशरीरमेव तत् एतत् शरीरस्य बलेन भोगं करोति। यावत्पर्यन्तं तत् अन्यः जीवः एतस्य उपरि आक्रान्तः भवति तावत्पर्यन्तं तस्य अन्यस्य जीवस्य प्रेतस्य अपरस्य निवृत्तिः भवति चेत् अनन्तरं सः सम्यक् भवति। तदेव भूतप्रेत पिशाचादिकम् इत्यादिरूपेण अन्यान्यरूपेण उपपाद्यन्ते। तत्सर्वं शरीरं न, शरीरसदृशं तत्। शरीरसदृशत्वादेव हेतोः कर्मानुभवः न भवितुमर्हति। अत एव अत्रैव बहुकालपर्यन्तम् अटन्ति। स्वापेक्षया निम्नं कृशम् असमर्थं शरीरं भवति चेत् तत्र प्रविश्य अनुभवं प्राप्नुवन्ति। अतः तत्तादृशः भावः तत्र उच्यते। तदिदं किं तत् एकाक्षरी एकं क्षणं तदत्र अस्य अधिकरणस्य पारायणम्। अतः व्रीह्यादिशरीरकं जन्म नास्ति, केवलं व्रीह्यादिभावः इति चेत् व्रीह्यादिसंश्लेषमात्रम्। संश्लेषमिति चेत् सम्बन्धः, संयोगः तदाश्रित्य आगच्छति अग्रे अग्रे। अवरोहन्तो जीवाः व्रीह्यादिभावेन जायन्ते इति श्रूयते। मेघो भूत्वा प्रवर्षति तैः व्रीह्यवा ओषधिवनस्पतयः तिलमाषा इति जायन्ते इति। ते किं व्रीह्यादिशरीरा जायन्ते उत अन्यैः क्षेत्रज्ञैः व्रीह्यादिशरीरैः अधिष्ठितान् व्रीह्यादीन् आश्लिष्यन्ति इति संशयः। जायन्ते इति वचनात् व्रीह्यादिशरीरभोक्तारो जायन्ते एव इति पूर्वः पक्षः राद्धान्तस्तु व्रीह्यादिजन्महेतुभूतकर्मविशेषाश्रवणात् व्रीह्यादिसंश्लेषमात्रमेव जायन्ते इति। जन्मवचनम् औपचारिकं ब्राह्मणादिशरीरभावे हि रमणीयचरणाः कपूयचरणाः इति जन्महेतुभूतं पुण्यपापरूपं कर्म श्रूयते। सूत्रार्थस्तु अन्याधिष्ठिते अन्यक्षेत्रज्ञाधिष्ठिते व्रीह्यादौ संश्लेषमात्रम्। कुतः पूर्ववदभिलापात्
आकाशादिभाववत् केवल व्रीह्यादिभावाभिलापात् जन्म हेतुभूतकर्म अनभिलापात् इत्यर्थः। अशुद्धमिति चेत् न शब्दात् यद्यपि व्रीह्यादिभावेन जायन्त इत्यत्र जन्म हेतुभूतं कर्म न श्रुतं तथापि पूर्वश्रुतम् इष्टादिकर्म अग्निशोमीयादिहिंसा गर्भत्वेन अशुद्धं हिंसात्वेन अशुचि व्रीह्यादिजन्मनोऽपि हेतुर्भवतीति चेत् न। अहिंसात्वश्रवणात् पशोः हि संज्ञपनस्य स्वर्गावाप्तिसाधनभावादिव साधनभाववादिशब्दः श्रूयते। हिरण्यशरीर ऊर्ध्वः स्वर्गं लोकमेति न वा उवा एतन्म्रियसे नरिष्यसि इत्यादिः। रेतस्सिग्योगोऽथ अथ तदन्तरभावी रेतस्सिग्योगः अवरोहतां जीवानाम् अन्नेन संसृष्टानां रेतस्सिग्भिः देहिभिः सह उक्तः सम्बन्धः यथा केवलं योगमात्रं तथा व्रीह्यादियोगोऽपि सम्बन्धमात्रमेव। इतश्च व्रीह्यादिसंश्लेषमात्रं व्रीह्यादिभावानन्तरं रेतस्सिग्योगः श्रूयते। यो ह्यन्नमत्ति यो रेतः सिञ्चति तद्भूय एव भवति इति। अत्र हि पुरुषसंश्लेषमात्रमेव श्रुतम् एवमेव व्रीह्यादिभावेऽपि इत्यर्थः। योनेः शरीरं योनिप्राप्तेः पश्चादेव अवरोहतो जीवस्य शरीरप्राप्तिः तत्रैव सुखदुःख उपभोगात् ततः प्राक् आकाशादिषु तत्तत्संश्लेषमात्रमेव इत्यभिप्रायः। इति अन्याधिष्ठिताधिकरणम्। अवरोहन्तो जीवाः व्रीह्यादिभावेन जायन्ते इति श्रूयते। जीवः स्वकीय कर्मानुगुणं पुण्यानुगुणं इंद्रादिलोकं प्राप्नोति सोमो राजा भवति इत्याद्युक्तरीत्या तत्तच्छरीरो भूत्वा तत्र पुण्यकर्म फलं भुङ्क्ते। क्षीणे पुण्ये मर्त्यलोकं विशन्ति। तदानीं तु आकाशात् वायुः वायोः अभ्रं भवति। अभ्रो भूत्वा मेघो भवति। मेघो भूत्वा प्रवर्षति। ओषधिवनस्पत्यादिभावं प्राप्नोति। व्रीह्यादिभावेन जायन्ते। तत्र व्रीह्यादिभावपर्यन्तं तु तत्र केवलं तत्सादृश्यमात्रम् इत्युक्तम्। सादृश्यमात्रमिति चेत् आगन्तुं कश्चन अवलम्बनविशेषः अपेक्षितः, अतः तम् अवलम्ब्य आयाति। ये केचन कर्मानुगुणत्वेन रूपेण तत्तच्छरीराः एव भवन्ति, तान् अवलम्ब्य तत्सदृशशरीररूपेण भूत्वा समायाति। व्रीहिभावे तु पुनः शरीरमेव धारयति वा इति विचारः। यतोहि श्रुतिः वक्ति व्रीह्यादिभावेन जायन्ते। व्रीह्यादिभावेन जायन्ते इति चेत् व्रीह्यादि
शरीरभावेन जनिं प्राप्नुवन्ति, उत्पत्तिं प्राप्नुवन्ति इत्यर्थः। तत्र स्पष्टं वाक्यम् इतोपि छान्दोग्योपनिषद्वाक्यं मेघो भूत्वा प्रवर्षति ते इह इति चेत् प्रवर्षः अभवत्, प्रवर्षरूपेण आगताः, जलरूपेण आगताः, वृष्टिरूपेण आगताः इत्यर्थः। ते इह अत्र लोके पृथिवीं प्रविश्य ओषधिवनस्पत्यादिरूपेण भूत्वा तत्सस्यादिभ्यः व्रीहिः, तिलं, यवः इत्यादिरूपेण जायन्ते। व्रीहियवाः ओषधिवनस्पतयः, तिलमाशाः इति नवधान्यादिरूपेण, नवविधम् इत्युक्तम्, अन्यदपि सर्वं ग्राह्यं तत्र। अतः तत्तद्रूपेण सह जायते, जायन्ते इत्यर्थः। जायन्ते इति जनिः, उत्पत्तिः इत्येवं रूपेण वचनं वर्तते। यथा शिशुः मातुः गर्भात् जायते, तथा ओषधिवनस्पतिभ्यः तिलमाशाः जायन्ते, उत्पद्यन्ते। पांचभौतिकशरीरं प्राप्य खलु जायते शिशुः मातुः गर्भात्। एवं व्रीह्यादिशरीराः ओषधिवनस्पतिभ्यः जायन्ते। ते व्रीह्यादिशरीराः जायन्ते उत अन्यैः क्षेत्रज्ञैः व्रीह्यादिशरीरैः अधिष्ठितान् व्रीह्यादीन् आश्लिष्यन्ते इति संशयः। जनिस्तु अस्ति, उत्पद्यन्ते, कर्मानुगुणत्वेन रूपेणापि उत्पत्तिर्वर्तते, एवञ्च गत्वा अपि पुनरायान्ति। उभयं तत्र अस्माभिः ग्राह्यम्। ये स्वकर्मानुगुणं जायन्ते ते तु तत्तच्छरीरादिकमेव अवाप्य तत्तत् कर्मफलं भुञ्जन्ति। तत्तु वायुवादिलोकेष्वपि वर्तते तत्तच्छरीरः, परन्तु एषः तु जीवः अत्र लोके समागत्य पुण्यादिकं कर्म विधाय तत्फलरूपेण स्वर्गादिलोकं प्राप्य तदनुभूय क्षीणे पुण्ये मर्त्यलोकं विशन्ति इत्युक्त इत्या अवरोहणं। तद् अवरोहणवेलायां तु वायु अभ्रवर्षादिरूपेण समायाति। तत्र तु तत्तच्छरीरो न भवति, तमाश्रित्य आयाति। तत्सदृशो भूत्वा तमाश्रित्य आयाति। अत्र व्रीह्यादिभावेन यद्भवति तत्रापि सः स्वकर्मानुगुणं व्रीहिभावं न प्राप्नोति। नाम व्रीहिशरीरः न भवति, यतोहि तत्र तेन कर्मफल अदनुरूपं किमपि नास्ति। यः व्रीह्यादिभावेन आगतवान् तमाश्रित्य गच्छति इत्यर्थः। अग्रे गच्छति, जन्म अवाप्तुं गच्छति। अतः तत् संश्लेषमात्रम् इति एतेषाम् अभिप्रायस्य कृते बीजं तत्र वर्तते। अतः स्पष्टयति अन्यैः क्षेत्रज्ञैः व्रीह्यादिशरीरं प्राप्य अन्ये च जीवाः एवं रूपेण उपजनिं प्राप्तवन्तः एव। तामाश्रित्य तदधिष्ठितान् व्रीह्यादीन् आश्लिष्यन्ति।
एकः जीवः पूर्वमेव तं शरीररूपेण उपादाय धान्यादिरूपेण आगतः, औषधिवनस्पतिरूपेण आगतः, तमेव आश्लिष्य संस्पृश्य एषः अग्रे सरति। यतोहि एतस्य कृते कर्मफलभोगः नास्ति, केवलम् अग्रे गमनमेव। कियत्पर्यन्तं गमनम् इति चेत् शरीरादिकं प्राप्य मातुः गर्भाशयात् उपजनिर्वर्तते खलु, अथवा मातुः गर्भाशये शरीरमेव अवाप्य अवस्थितिः अस्ति खलु तावत्पर्यन्तम्। अतः स्पष्टयति व्रीह्यादिशरीरैः अधिष्ठितान् व्रीह्यादीन् आश्लिष्यन्ति इति संशयः। व्रीह्यादिशरीराः एव जायन्ते अथवा अन्याधिष्ठितान् तान् शरीरान् आश्लिष्य जायन्ते इति प्रश्नः। न जायन्ते इति वाक्यमस्ति खलु, अतः शरीरान् आश्लिष्य आयन्ति इति तु योग्यं न भवति। जायन्ते इति विद्यमानत्वात् तच्छरीराः एव जायन्ते इत्येव वक्तव्यम्। अतः एतेषां कृते व्रीह्यादिकमपि शरीरमेव भवति। परन्तु शरीरप्राप्त्या यः कर्मफलभोगः वर्तते तत्तु तस्य कृते नास्ति। अतः तच्छरीरमवाप्य किं करोति? अतः शरीरस्य केवलम् आलम्बनरूपेण उपादाय अग्रे गच्छति। तदानीमेव कर्मफलभोग अत्ता यो जीवो वर्तते तदपेक्षया एषः किञ्चित् वेगेन अग्रे सर्तुं शक्नोति। अत एव नातिचिरेण इत्येवं रूपेण पूर्वमपि प्रोक्तम्। व्रीहिभावपर्यन्तं एषः नातिचिरेण इति चेत् तदग्रे नास्ति वा इति चेत् तदग्रेपि अस्ति। यतोहि तत्रापि केवलम् आश्लेषमात्रमेव इति दर्शयितुं स्पष्टरूपेण अवगमयितुं पृथग् अधिकरणम् उपादाय उपपादनार्थं प्रयासः कृतः। अन्यथा तस्मिन्नेव अधिकरणे एतदपि उपपाद्य परिपूरयितुं शक्यते स्म। परन्तु व्रीह्यादि भावः साक्षादस्मत्कृते उपलभ्यमानरूपेण भवति। तद्वयं भुञ्जामः। भुक्तं तु पक्वं भवति। पक्वं यद्भूतं तत् रसादिरूपेण भवति। अस्थि मज्जादिकं प्रविशति। वीर्यरूपेण तु किञ्चित् कश्चन भागः स्थिरो भवति। तत्सामर्थ्यविशिष्टः वीर्यभागः पञ्चमाबाहुतौ योषित्प्रवेशं करोति। तत्र शोणितादिना शुक्रशोणितादिना मिश्रितं सत् शरीरभावं प्राप्नोति। तत्रैव एतस्य कृते कर्मफलभोग अधनार्थं शरीरभावः। तावत्पर्यन्तं तु तस्य कृते कर्मफलभोगः नास्ति। आहुतिचतुष्टये कर्मफलभोगस्य अभावात् तत्र सर्वत्रापि सादृश्यापत्तिः संश्लेषमात्रमेव। सादृश्यापत्तिः भवति अथवा संश्लेषमात्रं, सम्बन्धमात्रं, संयोगमात्रं, आवलम्बनमात्रम् इत्यर्थः। तत् कथं वक्तव्यम् इति चेत् इतोपि सरलरूपेण वयम् अवगन्तुं शक्नुमः। केचन पूर्वाचार्याः एव योगभ्रष्टरूपेण जायन्ते। ते तु स्वतः ज्ञानिनः एव। ते तु केवलं किमपि अवशिष्टं वर्तते तद् भोक्तुमत्र आगताः। तदभवत् चेत् ते इतः निर्गच्छन्ति। तावत्पर्यन्तमेव अत्र तिष्ठन्ति। एवं तच्छरीरं तस्य कृते किमर्थमिति चेत्
केवलं तदीयशिष्टकर्मभोगार्थमेव। तत्तु तस्य कृते यथा अस्मदादीनां शरीरम् अनाद्यविद्यासञ्चित अनन्तकर्मफलभोगार्थं भवति, तत्सादृशं न भवति। एवम् एषः अवरोहणार्थम् अपेक्षितं यावत् तावदेव आश्रयणं कृत्वा समागच्छति। यथा एकः दीर्घं स्तम्भम् आरुह्य अवरोहणवेलायां स्तम्भं परिपूर्णरूपेण आलिङ्ग्य नायाति, यावदपेक्षितं तावदेव स्पृष्ट्वा नीचैः समागच्छति, अतिवेगेन आगच्छति। अवरोहणं सर्वत्रापि वेगेनैव भवति। ऊर्ध्वगमनवेलायामेव महान् प्रयासः। कन्दुकमपि गच्छति उपरिष्टात् अस्माकं प्रयासेन, प्रकर्षेण येति, आगमनवेलायां तु वेगेन समागच्छति। एवं एषः जीवः अपि वेगेनैव समायाति, केवलम् आश्रयणं कृत्वा अवलम्बनम् अपेक्षितं खलु। उपरिष्टात् अन्तरिक्षलोकात् भूमौ समागत्य पुनः कर्मफलभोगार्थं शरीर अवाप्त्यादिकम् अपेक्षितं खलु, तदर्थम् इत्यर्थः। तदत्र दर्शयति। व्रीह्यादि राद्धान्तस्तु व्रीह्यादिजन्म हेतुभूत कर्मफल विशेष अश्रवणात्। व्रीह्यादि भावं प्राप्तव्यं चेत् तदर्थम् अपेक्षितकर्मादिकं नास्ति। कर्म अस्ति चेत् तदर्थं तत्तादृशं प्राप्नोति। यतोहि श्रुतिवाक्यमपि वक्ति, कपूयचरणाः कपूयां योनिम्, एवञ्च शुभकर्माणः शुभां योनिं प्राप्नुवन्ति, रमणीयचरणाः रमणीयां योनिं प्राप्नुवन्ति। तादृशयोनिप्राप्तिपर्यन्तमपि रमणीयकर्मणः भोगस्य अवकाशः नास्ति। अतः तत्र कुत्रापि न भवति, तत्र सर्वत्रापि संश्लेषः एव। व्रीह्यादि संश्लेषमात्रमेव। कुतः? कर्मविशेष अश्रवणात्। व्रीह्यादि जन्म हेतुभूतकर्म किमपि नास्ति। हेतुभूतं कर्म वर्तते चेत् व्रीह्यादिभावं प्राप्नोति। यथा एकः जीवः तत्तादृश कर्म हेतुभूतत्वेन रूपेणैव व्रीह्यादिभावं प्राप्यैव जायते। सस्यादिरूपेण भवति, पाषाणादिरूपेण भवति, अन्यान्यरूपेण भवति। सः तावत्पर्यन्तं तत्रैव तद्रीत्या एव भवति। पुनः पुनः तत्रैव वर्तुलरूपेण परिवर्तितोपि भवति। परन्तु एषः एवं नास्ति। समागच्छति, आगत्य जायन्ते इति अस्ति खलु इति चेत् तद् जायन्ते इति तु औपचारिकं। तत्र व्रीह्यादि संश्लेषमेव जायन्ते इत्येवं रूपेण उक्तं। जनिर्नास्ति तत्र, औपचारिकं तत्। कथमुच्यते इति चेत् तदेव उक्तं। जन्मनः तत्र तु कारणभूतं ब्राह्मणादिजन्म अथवा चाण्डालादिजन्म, स्पष्टं प्रोक्तं। तत्र कर्म रमणीयं कर्म, अत्र कुत्सितं कर्म। यत् फलं दातुम् आरब्धं तत्फलं तु भुक्तमेव अनेन। भुक्तत्वात् शिष्टस्यै कृते एव भोगार्थमत्र आगच्छति। शिष्टभोगार्थम् आगच्छति चेत् तदर्थम् अपेक्षितं शरीरम् आवश्यकं खलु। मध्ये मध्ये एव तत्र गच्छति चेत् तत्तादृशकर्मणः अभावात् तत्र कथं सः भोगं कर्तुं शक्नोति? न भवत्येव। भोगस्य कृते अवकाशस्यैव अभावात् इत्यर्थः। यदि वर्तते तर्हि तत् शरीरादिकं प्राप्नोति।
अत्र आगत्यापि तच्छरीरमेव अवाप्तव्यं। यदि तत्तादृशं किमपि कर्म नास्ति तर्हि सः पूर्वतन कुत्सितकर्म यद्वर्तते अथवा रमणीयं कर्म यद्वर्तते तद्भोगार्थं यावता पञ्चमाहुतिः न भवति तावता आलम्बनमात्रं कृत्वा समायाति इत्यर्थः। व्रीह्यादि संश्लेषमात्रमेव व्रीब्राह्मणादिशरीरभावे हि रमणीयचरणाः कपूयचरणाः इति जन्महेतुभूतं पुण्यपापरूपं कर्म श्रूयते। तत्र कर्म श्रूयते। अत्र व्रीह्यादिभावे तु कर्म किमपि न श्रूयते। कर्म श्रूयते चेत् तदानीं तत् शरीरं प्राप्नोति। कर्म नास्ति चेत् तत्र न शरीरम् अधिगच्छति। अतः अन्य अधिष्ठितः अन्यजीवम् अधिष्ठाय इत्यर्थः। व्रीह्यादिभावेन तु अन्यः जनिं प्राप्तः एव, तम् आश्लिष्य अग्रे सरति इत्यर्थः। व्रीह्यादि संश्लेषमात्रं कुतः पूर्ववदभिलापात् आकाशादिभाववत् केवलव्रीह्यादिभावाभिलापात् यथा आकाशादिभावः तथा अत्रापि व्रीह्यादिभावः एव। कुतः इति चेत् कर्महेतुभूत जन्महेतुभूत कर्म अनभिलापात् पूर्ववत् अभिलापात् पूर्ववत् कर्म अभिलाप कर्मणः अनभिलापात् इत्यर्थः। कर्म इत्याकारकं तु तत्र न प्रोक्तं खलु तद्वत् इत्यर्थः। पूर्ववदभिलापः पूर्वं तु उक्तं जन्महेतुभूतत्वेन रूपेण तु कर्म भवति इति। जन्महेतुभूतत्वेन रूपेण कर्म नास्ति इत्युक्तं। तन्नास्ति चेत् अत्रापि नास्ति। अतः एतस्य कृते कर्म अनभिलापात् एषः तत्तादृशं शरीरं न प्राप्नोति, संश्लेषमेव प्राप्नोति अथवा तत्सादृश्यमेव प्राप्नोति इत्यर्थः। अतः संश्लेषः सादृश्यम् इत्यनयोर्मध्ये कदाचित् भेदः अपि नास्ति। तत्सदृशं किञ्चित् शरीरवत् विद्यमानं प्राप्य अग्रे गच्छति, अथवा तत् शरीरम् सदृशम् इत्यपेक्षया तत्संश्लेषः इत्याकारकः इतोपि उत्तमः। तत्सम्बन्धमवाप्य इत्यर्थः। आश्रित्य अवलम्बनं कृत्वा इति। न अशुद्धमिति चेत् न शब्दात् व्रीह्यादिभावेन जायन्ते इत्येतदेव योग्यमपि भवति खलु। कुतः इति चेत् जन्महेतुभूतं कर्म न श्रुतं तथापि पूर्वं श्रुतम् इष्टादिकर्म नाम इष्टं कर्म खातादिकर्म करोति तत्फलरूपेणैव सः चन्द्रमसं लोकं गच्छति धूम्रमार्गेण तत्र अनुभवति। परन्तु तत्र यत् इष्टं कर्म कृतं खातादिकर्मापि कृतं तत्र पुण्यं कर्म यद्यपि पुण्यकर्मणि अपि मध्ये मध्ये कुत्रचित् हिंसादिकं भवति खलु। खातादिकं करोति तटाकनिर्माणार्थं, तत्र केचन जीवाः मृताः भवन्ति। यद्यपि प्रायश्चित्तम् अनुतिष्ठते तथापि हिंसादिकं कृतमेव तत्फलभूतरूपेण व्रीह्यादिशरीरं प्राप्तुं शक्नोति खलु सः। अन्यशरीरादिकम् एवं यज्ञयागादिकं करोति, पशुविशसनं करोति पशुयागे, ज्योतिष्ठोमयागे, स्वर्गफलप्रापकं तत्र पशुविशसनं भवति चेत् पशोः हिंसा अभवदेव। तद् हिंसायाः फलरूपेण
यद्यपि ज्योतिष्ठोम कर्म कृतम् अतः तत्फलरूपेण स्वर्गसुखम् अनुभवति, परन्तु हिंसा कृतं खलु तद् हिंसायाः फलरूपेण विद्यमानं तु एतादृशव्रीह्यादिभावादिकम् अचेतनभावादिकं मेघादिभावादिकं वरुषादिभावादिकं तच्छरीरादिकम् अवाप्नोति इति कथनेन का हानिः? चेत् तत् पुण्यं कर्म करोति चेत् तत्र यत्किमपि लघु पापादिकं भवति चेत् तत् पापरूपं न भवति। पशोः विशसनं करोति चेत् तत् पशुविशसनं हिंसारूपमेव न इति शास्त्रे साधितम्। यद्यपि पशोः प्राणविशसनं भवति, परन्तु तत् पशुविशसनक्रमः अस्ति, तत् क्रमेण करोति चेत् तत्कृते केवलं प्राणवियोगः भवति। तादृश पशुविशसनद्वारा यस्य पशोः प्राणवियोगो जातः तत्कृतेपि फलम् इत्याकारकं तु मोक्षलोकमेव। एवं चेत् तत्तादृशं कर्म करोति चेत् तत्कृते तत् हिंसारूपम्, अतः हीनं कर्म इत्येवं रूपेण न भवति तत्। एवं चेत् शास्त्रं हीनं कर्म कुत्र उपदिशत्? छात्रः शिक्षकः छात्रम् अध्यापयति, अध्यापनवेलायां मध्ये मध्ये तं ताडयति, गर्जति, निन्दति, हिंसा भवत्येव तत्कृते। पिता पुत्रं पालयति, 10 वर्षाणि ताडयेत् इत्युक्तरीत्या ताडनादिकमपि करोति, हिंसा अभूत् खलु, अतः तत्कृते फलं प्राप्नोति। तत्तु हिंसा नास्ति, तत्तु शिक्षणं। विना अपराधं यदि कदाचित् तत्कृते ताडनादिकम् अकरोत् तर्हि तत् हिंसारूपं भवति। सापराधं तं दण्डयति चेत्, अधिकारी भूत्वा दण्डयति चेत् तदानीं तत्कृते तु तत् पुण्यपाप्रापकमेव भवति। न केवलं तावदेव, यः शिक्षितः सोऽपि सत्संस्कारादिकम् अवाप्य अग्रेसरः एव भवति, अतः तत् पापरूपमेव न भवति। यथा लोकेपि तथा पशुविशसनमित्याकारकं तु पापरूपमेव न, प्रत्युत तत् मोक्षप्रापकं। पशुविशसनं कृत्वा कर्ता एषः, होता एषः, यजमानः स्वर्गं प्राप्नोति, परन्तु यस्य पशोः विशसनम् अभवत् स च पशुः न स्वर्गमधिरोहति, कदाचित् मुक्तः अपि भवति। अतः तत् हिंसारूपणमेव नास्ति। अतः पशु प्राणत्यागः, पशोः हिंसा, पशुनाशः इति नोच्यते, पशुसंज्ञपनम् इत्युच्यते। पशोः प्राणविशसनं, प्राणस्य पृथक्करणं, प्राणानां पृथक्करणं, संज्ञपनम् इत्येव उच्यते। अतः स्वर्गावाप्तिसाधनभावादिशब्दः श्रूयते। हिरण्यशरीरः ऊर्ध्वः स्वर्गमेति यश्च पशुः संज्ञपितः स च पशुः स्वर्गं लोकमेति। स्वर्गशब्दः अत्र मोक्षपर्यायः। कथं गच्छति चेत् हिरण्यशरीरः ऊर्ध्वं गच्छति। हिरण्यशरीरः चेत् प्रकाशशरीरः, पूर्णरूपेण प्रफुल्लितशरीरः हिरण्यशरीरः, प्रकाशशरीरः एषः पशुः ऊर्ध्वं गच्छति इति तत्कृते मोक्षस्यैव अभिधानात् ऊर्ध्वगतिरेव उक्ता इत्येवं रूपेण विद्यमानत्वात् तत् कृत्यमेव हेयं न। अतः पशुहिंसा न हिंसारूपा इत्येवं रूपेणैव शास्त्रेषु बहुत्र साधयति। यथा
शिष्यस्य हिंसा, शिष्यविषयकहिंसा, पुत्रविषयकहिंसा हिंसा न भवति। प्रशिक्षकः शिक्षार्थिनं शिक्षयति तद् हिंसारूपं न भवति। दण्डाधिकारी दण्डिनं दण्डयति, यद्यपि सः दण्डः हिंसारूपेण भाति, परन्तु सा हिंसा न भवति, यतोहि तत् शिक्षणार्थं क्रियमाणम्। अन्यथा सर्वेपि दण्डाधिकारिणः पापिनः एव भवेयुः। ते पापभीतिं धारयन्ति। किमर्थमिति चेत् कदाचित् अज्ञानेन अस्माभिः दण्डाधिकारस्य अन्यथा उपयोगं कृत्वा निरपराधिनः कृते अपराधविषयकदण्डादिकं प्रदद्मः चेत् तत्फलं तु अस्माभिः भोक्तव्यम् आपतति इति कृत्वा ते भीताः भवन्ति। अतः दण्डाधिकारी पदं यद्वर्तते तत् अत्यन्तं क्लिष्टकरम्। एकरीत्या तु तत् अत एव तत्तादृशं स्थानम् अधिकर्तुं नेच्छन्ति। अज्ञानेन कदाचित् अपराधादिकं भवति चेत् निरपराधिनं शिक्षयामः चेत् इति। एवं रूपेण स च दण्डः दण्डो नास्ति, वस्तुतः दण्डो भवति चेत् अपराधी तत्कृते दीयमानः दण्डः गुणाय कल्पते, दोषाय न भवति। अतः तत् पुण्यरूपमेव। तं शिक्षयामः, शिक्षितः सः अग्रे लोककल्याणाय भवति, आत्मकल्याणायापि भवति। आत्मानम् उद्धर्तुं प्रयतते खलु अनन्तरम्। अतः न वा उवा एतं म्रियसे न रिष्यसि। एतत् म्रियसे इति तु न वा उ नैव। एतत् मृतो भवति, एषः गौः, एषः पशुः मृतो भवति इत्यपि न, प्राणत्यागं कृत्वा गच्छति इत्यपि न रिष्यसि, अपि तु संज्ञपितो भवति। केवलं प्राणं, मुख्यप्राणं पृथक् कृत्य अग्रे सरति, तत् ऊर्ध्वगामी भवति। तदर्थं यदपेक्षितं शरीरं गमनार्थं तत् हिरण्यशरीरं, प्रकाशशरीरं प्राप्नोति इति स्पष्टरूपेण वारं वारं श्रुतिः कीर्तयति पशुयागप्रकरणे। न वा उ वा एतन् म्रियसे न रिष्यसि इति। किञ्च यः अवरोहति जीवः सः व्रीह्यादिभाव अनन्तरं रेतसः योगं प्राप्नोति। रेतसा सिक्तो भवति, रेतसिग्योगः। अन्नेन संसृष्टानां रेतसिग्भिः देहिभिः सह उक्तः सम्बन्धः। व्रीह्यादिभावं प्राप्नोति, अन्नरूपेण गच्छति, अन्नेन संसृष्टानां रेतसिग्भिः, रेतसः सिग् इति चेत् तस्य एकः घनीभूतः भावः, तत्तादृशैः देहिभिः सह तस्य सम्बन्धः उक्तः। कस्य? व्रीह्यादिभावं प्राप्तस्य।
यथा केवलं योगमात्रं सिग्योगः तेन रेतसिग्योगः भवति तस्य रेतसिग्योगं प्राप्य योषित् प्रवेशं करोति योगं प्राप्य इति चेत् सम्बन्धं प्राप्य स्पष्टरूपेण अग्रे व्रीह्यादिभाव अनन्तरं रेतसिग् यद्वर्तते तत्र योगः उक्तः संश्लेषः उक्तः तत्तादृशः एव संश्लेषः अत्रापि व्रीहिभावेपि व्रीहिरूपेण जायते रेतसि संयुक्तो भवति इत्येवं रूपेण कथनापेक्षया व्रीहिभावेपि संश्लेषः एव एवञ्च अत्रापि रेतसिग् यद्वर्तते तत्रापि संश्लेषः एव योगः एव अग्रे योगस्यैव उक्तत्वात् तत्पूर्वतनव्रीहिभावेपि व्रीहियोगः एव व्रीह्यादिभावयोगः एव संश्लेषः एव इति स्पष्टं भवति इति अर्थं दर्शयति यथा केवलं योगमात्रं तथा व्रीह्यादियोगोऽपि योगमात्रं सम्बन्धमात्रमेव अतः इतश्च व्रीह्यादिसंश्लेषमात्रम् अग्रे रेतसिग्योगस्य प्रोक्तत्वादपि हेतोः व्रीह्यादिभावेपि संश्लेषः एव न व्रीह्यादिशरीरभावः इत्यर्थः इति यतोहि व्रीह्यादिभाव अनन्तरं रेतसिग्योगः श्रूयते तद्वाक्यमपि दर्शयति यो यो ह्यन्नमत्ति यो रेतः सिञ्चति तद्भूय एव भवति यो यो ह्यन्नमत्ति अन्नमत्ति सः रेतोरूपेण भवति रेतसिक् भवति तत् सिञ्चति तद्भूय एव भवति तत्र भूयः अधिकः सम्बन्धः सम्बन्धे सत्येव खलु अधिको भवति एकः गच्छति एकेन सह अन्यो युक्तः चेत् तदानीम् अधिको भवति अन्यस्य योगेनैव भूयस्त्वम् एषः जीवः अवरोहन् व्रीहिसंश्लेषानन्तरम् अन्नेन सह संश्लेषं प्राप्य रेतसिग्रूपेण यद्भवति तत्रापि संश्लेषं प्राप्नोति अतः भूयः भवति अतः रेतसिक् भूयो भूत्वा प्रविशति अधिको भूत्वा प्रविशति इत्यर्थः अवरोहतां सिञ्चति रेतसिग्योगः श्रूयते तत्र तद्भूय एव भवति इति अत्र हि पुरुषसंश्लेषमात्रमेव श्रूयते पुरुषस्य संश्लेषमात्रमेव सम्बन्धमात्रमेव एवमेव हि व्रीह्यादिभावः अपि श्रुतः इत्यर्थः किञ्च ततोऽप्यग्रे पंचमावाहुतौ योषित् प्रवेश अनन्तरं योनिप्रवेशानन्तरं शरीरं प्राप्नोति शुक्रशोणितादिसम्बन्धेन तद्वक्ति अत्र योनिप्राप्तेः पश्चादेव अवरोहतो जीवस्य शरीरप्राप्तिः योनेः प्रवेशानन्तरं शरीरम् अवरोहन् जीवः रेतसिक् योगं प्राप्य योनेः प्रवेशं करोति तत्र शोणितादिना सम्मिश्य शरीरम् अधिगच्छति गर्भे शरीरावाप्तिः भवति तत्रापि क्रमेण समयः भवति तत्सर्वं तु वयं वैज्ञानिकदृष्ट्या अवगच्छामः एव तत्रैव सुखदुःख उपभोगः तत्रैव इति चेत् गर्भाशये एव सुखदुःख उपभोगः 9 मासपर्यन्तमपि सः जीवः तत्र
रेतस्सिग्योगेन प्रविश्य तादृशं पिण्डरूपं शरीरमवाप्य मंदं मंदं वर्धमानः गर्भगत सुख दुःखादिकमपि अनुभुङ्क्ते। अतः मातुः आहारादि सम्बन्धेन यद्यत् सुखादिकं भवति तत्सर्वमपि तदन्तर्गत शिशुकर्माधारेणापि भवति। अतः कदाचित् मातुः तत्तादृशकर्मसम्बन्धः नास्ति चेदपि गर्भगत शिशोः प्रारब्धं कर्म यत्किमपि अनुभोक्तव्यं वर्तते तदाधारेण एतस्याः आहारादिकं विभिन्नं भूत्वा तत्कृते गर्भाशये शरीरं प्राप्य विद्यमानस्य तस्य जीवस्य कृते अवरोहं प्राप्य आगतस्य तस्य जीवस्य कृते तच्छरीरेण सह तत्रत्यमपि सुखदुःखादिकम् अनुभुङ्क्ते। सुखमपि अनुभुङ्क्ते दुःखमपि अनुभुङ्क्ते उभयमपि वर्तते। अतः तस्मादेव कालात् शरीरप्राप्ति अनन्तरं उपभोगकालः। अतः तत्रैव सुखदुःख उपभोगात् ततः प्राक् अवरोहतो जीवस्य ततः प्राक्तनेषु च अवरोहतो जीवस्य आकाशादिभावेषु केवलं संश्लेषमात्रं सादृश्यापत्तिरेव केवलं तत्तत् सदृशो भूत्वा तत्तत् शरीरं। यथा वयम् एकं जीवविशेषं पश्यामः लोके कन्नडभाषायां तत्कृते गोसंबि इत्येवं रूपेण वदामः। तत्र अन्यभाषायां किं वदन्ति इति तु अहमपि न जानामि। यत् यस्य उपरि तिष्ठति तद्वर्णो भवति। यथा सस्यादि उपरि भवति चेत् सस्यादिवर्णः भवति, पाषाणस्य उपरि भवति चेत् पाषाणवर्णो भवति। कदाचित् श्वेतवस्त्रमत्र अस्ति तदुपरि आगच्छति चेत् तद्वर्णः एव सः भवति। एवं रूपेण वर्णविस्तारः तत्र भवति। एवं एषः केवलं तत्र तत्सदृशं किञ्चित् अवाप्य अवलम्बनं प्राप्य अग्रे अग्रे सरति इत्यर्थः। कुतः कर्मफलभोगस्य तत्कृते तत्र सम्बन्ध अभावात् तत् अनुक्तत्वात् इत्यर्थः। कर्मफलभोग अभावात् केवलं तत् संस्पृश्यैव समायाति। अतः आकाशादि ततः प्राक् आकाशादिषु नाम अवरोहं कुर्वन् विद्यमानः सः जीवः आकाशः वायुः अभ्रः एवं मेघः वर्षः ओषधिवनस्पत्यादिकं व्रीहिभावः रेतोभावः तत्र सर्वत्रापि संश्लेषमात्रमेव इत्यभिप्रायः इति अन्याधिष्ठिताधिकरणम्। अन्याधिष्ठिते पूर्ववदभिलापात् अशुद्धमिति चेन्न शब्दाद्रेतस्सिग्योगोथा योनेः शरीरम् इति सूत्रचतुष्टयात्मकम् इदम् अन्याधिष्ठिताधिकरणं सम्पूर्णम् इति श्रीभगवद्रामानुजविरचिते वेदान्तदीपे तृतीयस्याध्यायस्य प्रथमः पादः। श्रीमते रामानुजाय नमः इति वैराग्यपादः सम्पूर्णः। अथ द्वितीयः उभयलिङ्गपादः सन्ध्ये सृष्टिराहहि। स्वप्ने सृष्टिः। सन्ध्या नाम स्वप्नं। तत्र भगवानेव एतस्य कर्मफलस्य कर्मणः भोगार्थम् अपेक्षितरूपेण विद्यमानं निखिलमपि ज्ञानाकारमेव सृजति इति स्वप्नसृष्टिविषयः। अतः स्वप्नः सत्यः इति तदुपपादनार्थम् अग्रिमम् अधिकरणम् अग्रिमे पादे तदग्रे पश्यामः। जय श्रीमन्नारायण।